श्रीभूमिकान्तमरविन्दतरायताक्षं प्राणप्रिया परमपङ्कज कम्भुकण्ठं ब्रह्मेशवन्द्यमरदम् अमृतं भजामि। भृग्वत्रिकस्य ममरीच मध्ये स्थित्वासने कुसुमये समुधीरयन्तं श्रीशास्त्रधारमखिलं विखनो मुनीन्द्रं भूयो नमामि भुवनैकगुरुं प्रसन्नं। श्रीमते विकनसे नमः। भृगुमरीच अत्रिकस्य मेभ्यो नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्यद्विरदवक्त्रात्या पारिषत्याः परश्वतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। सर्वतस्मार्तादिकं कर्मनिखिलं येन सूत्रितं तस्मै समस्तवेदार्थविदे विघ्नसे नमः। सूत्राणामन्यक्लुप्तानां नेत्रं यच्चस्तडीकृतं सूत्रं वैघानसम्बन्धे भगवत्कर्मसूचकम्। ओं भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतकर्मणा भगवतानुगृहीतो भगवतानुध्यातो भगवन् ध्यात्वा भगवत्कर्म करिष्यामि तद्भगवा ननु मन्यतां प्राणानायम्याम्। अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य परव्यूह विभव अन्तर्यामि अर्चावतारस्वरूपस्य श्री भूनीलासमेत श्री श्रीनिवासस्वामिनः वैवाहिक महोत्सवाक्यंजकर्मणि स्तंडिलपरिधिपरिस्तरण सर्वोपकरण सुत्यर्थं सर्वत्र प्रोक्षणार्थं शुद्धि पुण्याहवाचनाक्यं कर्मकरिचिन्नादो निर्विघ्नेन परिसमा आवाप्यर्थं विश्वक्सेन आराधनाक्यंजकर्मणि तरंगकरकाराधनं करिष्ये।
ओम धारासप्तशतमानशेषधरचरित्र परिपूरितेषु अपोभिगृह्णन् प्रथमातकृष्णे कृणोमि दत्तागं सुचिरागं सुधर्मा जिनमा पश्चिमा शिवतमा शान्ता शान्तरमा शुभा शुभतमा पूता पुतरमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृतामृतरसाः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः ये ते शतंवरुणे सहस्रं यज्ञया पाजावितरा पुरुत्रा तेभ्यो न इन्द्रस्य विदोदविष्णन् विश्वे देवा मञ्जन्तमृतस्वस्त्या अस्मिन् कुम्भे वरुणमावाहयामि प्रजेतसमावाहयामि रक्ताम्बरधरमावाहयामि यातस्पतिमावाहयामि वरुणाय नमः आसनं समर्पयामि वरुणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि वरुणाय नमः प्रजेतसे नमः रक्ताम्बरधराय नमः यातस्पतये नमः पुष्पाणि समर्पयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि सुधीश्वराय विद्महे पाशहस्ताय धीमहि तन्नो वरुणः प्रचोदयात् वरुणाय नमः सर्वोपचारान् समर्पयामि आदौ निर्विघ्नेन परिसमा आवाप्यर्थं विश्वक्सेनाराधनं करिष्ये विश्वक्सेनं चतुर्बाहुं सिंहचक्रसमन्वितं जयापतिं शृङ्गकेतं सुपुष्परसमाहनं पूर्व आषाढोद्भवं देवं दक्षिणामुखमर्चयेत् आग्नेययुगस्मात् त्वा विश्वेशदात्मं हि दौनशम्भो वैराजन्ते सोदन्निसत्तां प्रणीष्यामि देशो व्यवधानावनादरयामि सस्तान्दनिदान्तरात् पद्माकारमण्डले वोम्बुः विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि नित्यानुभाग्यनमावाहयामि तद्दक्षिणे सूत्रपतिमावाहयामि वामे जगामावाहयामि सूत्रपति जगासमेत श्री विश्वक्सेनाय नमः आसनं समर्पयामि विश्वक्सेनाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि विश्वक्सेनाय नमः शान्ताय नमः हराय नमः अमिताय नमः नित्यानुभागिने नमः सूत्रवत्ये नमः जिगाये नमः सूत्रवते जिगासमेत श्री विश्वक्सेनाय नमः पुष्पाणि समर्पयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि विश्वक्सेन स्मृतो राजा भगवान् सर्वकर्मणः तस्माद्राज्यमुपासीत कर्मणां विघ्नशान्तये आरम्भे कर्मणां पुष्टिं विज्ञानां प्रजमात्युना कुर्यात् सपरिवारस्य विश्वक्सेनस्य पूजनं भवद्भिः अनुज्ञातः सुपुण्यं पुण्याहं वाचयिष्ये वाच्यतां सुपुण्याहं करोमि कुरुष्व स्वस्ति सुप्रोक्षितम् अस्तु प्रजापतिप्रियतां प्रियतां प्रजापतिः शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु गीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु गीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु गीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि अतो देवा अवन्तनो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य भागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन्ने विष्णोः कर्माणि पश्यति यतो व्रतानि पस्पशे इन्द्रस्य गित्यस्सखा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिमेव चक्षुरातरं तद्विप्रासो विपञ्यमोजाग्रभागं सस्समिन्धते विष्णोर्यत्परमं पदं द्रविणोदा द्रविणसस्त्वरस्य द्रविणोदा सनरस्य प्रियं सदे द्रविणोदा वीरपदे मिषन्नो द्रविणोधारा आसदे दीर्घमायुः भद्रं कर्णे विस्तृणुयामदेवा भद्रं पश्येमाक्षपर्यत्राः स्त्रीरङ्गैः स्तुष्टभागं सस्तनोभिर्विषेम देवहितं यदायुः शतमिन्न शरदो अन्तिदेवा यत्रानश्चक्राजरसं तनूनाम् पुत्रासो यत्र पितरो भवन्ति मानो मध्यारे सदा यक्तन्तोः अतिदर्द्योरतिथिरन्तरिक्षमतिधर्मादा सपिता सपुत्रः विश्वे देवा अतिथिः पञ्चजना अतिथिर्जातमतिथिर्जनित्वं यत्पुण्यं नक्षत्रं तद्भट्कुर्मेदोपगृहं यदा वै सूर्यवदेति अथ नक्षत्रं नयति यावत् तत्र सूर्यो गच्छेत् यत्र जघन्यं पश्येत् तावत् कृवेत यत्कार्ये स्यात् पुण्याः एव कृते ओं भूः भूर्भुवस्वरं श्रीभगवदाग्नया भगवत्किङ्कररूपं श्रीमन्नारायण प्रीत्यर्थं देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्री भूनिरासमेत श्रीनिवास स्वामिनः वैवाहिक महोत्सवाक्यञ्चकर्मणि सर्वत्र प्रोक्षणार्थं पुण्याहं भवन्तो पुण्याहं कर्मणोऽस्तु पुण्याहं कर्मणोऽस्तु पुण्याहं कर्मणोऽस्तु स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्वमेधाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति न बृहस्पतिर्दधात् पूर्वोक्तकर्मणि पूर्वोक्तनिमानाय पुण्याहं स्वस्तिं भवन्तो कर्मणि स्वस्ति कर्मणि स्वस्ति कर्मणि स्वस्ति ऋद्ध्यास्व हव्यैर्तमसोपसत्या मित्रं देवं मित्रधेयन्न अस्ति अनुराधान हविषा वर्धयन्तः सतञ्जीवेम सरतः समीराः पूर्वोक्तकर्मणि पूर्वोक्तनिमानाय पुण्याहं वृद्धिं भवन्तो कर्मऋध्यतां वृद्धिः समृद्धिः पुण्याहं समृद्धिः आबोहिष्टामयो भवस्तानपूर्त्ये तथातन महेरणाय चक्षसे योपशिवतमोरसस्तस्य भाजयते हनः उचितीर्व मातरः तस्मारङ्गमामवो यस्य क्षयाय जन्वथ आपो जनयथा जनः ओं पवमानस्वर्जनः पवित्रेण विजर्षणिः यः पोता स पुनातमा पुनन्तमा देवजनाः पुनन्तमनमोधिय पुनन्त विश्व आयमः जातवेदः पवित्रवत् पवित्रेण पुनाहिमा शुक्रेण देवदीत्यते अग्ने कृत्वा क्रतोकं वृणे
इत्ते पवित्रमर्चेषि अग्ने वितदमन्तरा ब्रह्मदेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनते देव्यागात् यस्यै पक्वे स्तनवो वीतपृष्ठाः तया मदन्तस्तदवार्त्येषु वयकुस्यामपतयोरगीनां वैश्वानरो रश्मिभिर्मापुनात् द्वादः प्राणिनि शिरोमयो भूः द्यावा पृथिवीपयसापयोभिः हर्रावने जिग्नये मापुनीतां बृहद्भिः सवितस्त्रुभिः वर्षिष्ठैर्ते वमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यं कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पापमानि रध्येति ऋषभिः संहृतकं रसं सर्वकं सपोदमस्यादि सुदितं मातरिश्वना पापमानीर्यो अध्येति ऋषभिः संहृतकं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधोदकं पापमानी स्वस्त्यजनीः सुदुःखा हि पयस्वतीः ऋषभिः संहृतो रसः ब्राह्मणेष्वमृतकं हितं पापमानीर्तिशन्तु नः इमल्लोकमधो अमं कामान् समर्थयन्तु नः देवीर्ते वै समाभृताः पापमानी स्वस्त्यजनीः सुदुःखा हि घृतश्चितः ऋषभिः संहृतो रसः ब्राह्मणेष्वमृतकं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पापमान्यः पुनन्तु प्रजापत्यं पवित्रं श्रुतोत्यामकं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रस्वनीति सहमापनात् सोमस्वस्त्यावरणः समीच्या यमो राजा प्रवृणाभिः पुनातु जातमेधा मूर्त्यगिन्त्यापुनात् तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजं शन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः प्रात्यान्ति देवार्पयो मार्जयन्तां दक्षिणायान्ति मासाः पितरो मार्जयन्तां प्रतीत्यान्ति शिवः पशवो मार्जयन्तां मदीत्यान्ति स्यापा ओषधयो वनस्पतयो मार्जयन्तामूर्ध्वायान्ति दिग्नः संवत्सरो यज्ञपदर्मार्जयन्तामतोधराधरैर्नागेभ्यो मार्जयन्ताम् अणोरणीयान् महतो महीयानात्मा गुहायां निहितोऽस्य दन्तोः तमकृतं पश्यति वेतशोको धातुप्रसादान् महिमानमीशम् सप्त प्राणा प्रभवन्ति तस्मात् सप्तार्चिषः समिधः सप्त जिह्वाः सप्त इमे लोका ये च चरन्ति प्राणा गुहाशयान् निहिताः सप्त सप्त अतः समुद्रा गिरयस्य सर्वेऽस्मात् स्यन्दन्ते सिन्धवः सर्वरूपाः अतस्य विश्वामोषधयो रसाश्च येनैष भूतस्तिष्ठत्यन्तरात्मा ब्रह्मादेवानां पदवीः कवीनां ऋषिर्विप्राणां महिषो मृगाणां श्येनो गृध्रानागस्वधिर्वणानागुं सोमः पवित्रमत्येतिरे भन्ने वरुणाय नमः विश्वक्सेनाय नमः पुनः पाद्रघ्याचमणीं समर्पयामि वरुणाय नमः विश्वक्सेनाय नमः यदा सुखं यदा स्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च
अखण्डकोटि ब्रह्माण्डनायकस्य श्री भूनिवासमेत श्रीनिवासस्वामिनः वैवाहिक महोत्सवाक्यंचक्रमणे प्रतिशरबंधन देवताराधनं करिष्ये। ओम शुचिवो हव्यामृत शुचीनागं शुचिकं हिणाम्यध्वरकं शुचिभ्यः अर्धेन सत्यमृतधाव आयं शुचिजन्मान शुचियप्पावगाः यमर्पयन्ति मनयो हविर्योचो हिडान्नर्वबुधा विराजन्ने तम्मयदोषाय स्याननाग्नं विपिनानि वदन्तु। ओम शेषमावाहयामि सहस्रशीर्षमावाहयामि अनन्तमावाहयामि नागराजमावाहयामि रक्षासूत्राधिष्ठान देवताभ्यो नमः। शेषाय नमः। आसनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि पुष्पाणि समर्पयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि। तत्पुरुषाय विद्महे सहस्रफलाय धीमहि तन्नः शेषः प्रचोदयात्। ओम स्वस्ति नो मिमीतामश्विना भगः स्वस्ति देव्यदेतर नर्वणाः स्वस्ति पूषा असुरो दधातन स्वस्ति द्यावा पृथिवी सुचेतुना स्वस्तये वायुमप्रवामहे सोमं स्वस्ति भवानस्य यस्पतेः बृहस्पतिं सर्वागणं स्वस्तये स्वस्तया आदित्यासो भवन्तु नः विश्वे देवानो अद्या स्वस्तये वैश्वानरो वसुरग्नि स्वस्तये देवामन्त्रभव स्वस्तये स्वस्ति नो रुद्रः पात्रं धासः स्वस्ति मित्रावरुणा स्वस्ति मध्ये रेवते स्वस्ति न इन्द्रस्याग्निस्य स्वस्ति नो अदिते कृधि स्वस्ति मन्धामनुजरेम सूर्या चन्द्रमथा विवा पुनरुद्धदाज्ञादाजानता सङ्गामेमहि स्वस्त्ययानन्तार्क्षमरिष्टणीं महद्भूतं दायसं देवतानाम् असुरग्नमिन्द्रासकं समत्सु बृहद्यशो नावामिवारोहेम नम्भो मुचामाङ्गिरा सङ्गयं च स्वस्त्यात्रेयं मनासा जतार्क्ष्यम् प्रियातवानिश्वरणं प्रपद्ये स्वस्तिं बाधेष्वभायन्नो अस्ति शुभागं शुभाम्। पूर्वकं शक्तिर्दक्षिणमपरङ्गतो देचेन्नन्दकोधस्तात् वासुकिरन्तरे श्वितरे स्त्राः विघ्नो विघ्नाधीशो प्रसादादिन्द्रो भयात् दुःखाद्यमो वर्णो विक्रमात् कुबेरोर्धक्षयाची सर्वाभ्यः भूनाभ्यः सम्यक् सुमनसः सर्वे रक्षन्तु। रयिः ककुत्मान् विदधद्विनष्टं रयिमत्विधानम् तस्मै ककुत्रे विकटाय पित्रे नमः। स्वस्तिदा विशस्पतिर्वृत्रः विमृधो वसी वृषेन्द्रः पुरयेतु न स्वस्तिदा भयङ्करः। श्रीनिवासस्वामिनः रक्षाबन्धन धारण मुहूर्त सुमुहूर्त अस्तु। ओम श्रिये जातस्त्रिय आनिरीयाय श्रियं वयोजरितृभ्यो दधाति।
श्रियं वसाना अमृतत्वमायन् भवन्ति सत्या सामिधामि तद्रौ श्रिय एवैनन्दत्रियामा दधाति सन्ततमृचावषट्कृत्यं सन्धत्तं सन्धीयते प्रजया पशुभिः य एवं वेद स्वस्तिदा विषस्पतिर्वृत्रः विमृधा वसे वृषेन्द्रः पुरयेतु नः स्वस्तिदा अभयङ्करः श्रीदेव्यै नमः रक्षाबन्धन धारण मुहूर्त सुमुहूर्त अस्तु मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मवर्चसः पितॄणां श्रोत्रं विष्णुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोदरी रसने सत्यायने सीता समुद्रवते सावित्री हनो देवी मह्यये महोधरणी महोत्यतिष्ठा स्वस्तिदा विषस्पतिर्वृत्रः विमृधा वसे वृषेन्द्रः पुरयेतु नः स्वस्तिदा भयङ्करः भूदेव्यै नमः रक्षाबन्धन धारण मुहूर्त सुमुहूर्त अस्तु विष्णुस्त्वां रक्षध्वजक्रमूर्धं धनुः पूर्वगं शक्तिर्दक्षिणमपरं गदोति चेन्नन्दकोधस्तात् त्वा सुकिरन्तरे स्वितरे स्त्राः विघ्नो विघ्नाधीशो प्रसादादिन्द्रो भयात् दुःखाद्यमो वरुणो विक्रमात् कुबेरोऽर्धक्षयाची सर्वाभ्यमूनाभ्यः सम्यक् सुमनसः सर्वे रक्षन्तु रक्षाबन्धन धारण मुहूर्त सुमुहूर्त अस्तु सुप्रतिष्ठितमस्तु अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्री भूनिरासमेत श्रीनिवास स्वामिनः वैवाहिक महोत्सवाक्यंचक्रमणि औपासनाग्नौ अग्निप्रतिष्ठापनं करिष्ये ओम शुद्धं शुद्धेन साम्ना शुद्धैरुक्थैर्वा वृद्धांशं शुद्ध आशीर्वान् ममक्ते गिन्द्र शुद्धो न आगहि शुद्ध शुद्धाभिरोतिमिः शुद्धोरयं निधार्य शुद्धो ममत्ति सौम्यः इन्द्र शुद्धो हिनोरयं शुद्धो वृत्राणि दाशुते शुद्धो वृत्राणि कृषे शुद्धो वायं सुदासति मयि देवाद्रविणमाजिदन्तां मय्यासेन स्वमयि देवहूतिः दैव्याहोता रावणघन्तपूर्वेरिष्टास्याम धर्मासमीराः मक्यं यदन्त मम जान हव्याकोति सत्यामनसो मे अस्तु ये नौमानिकाङ्कतमच्चनाहं विश्वे देवासो अधिभोजनामि देवी षडर्वेरुणक्रणोत विश्वे देवास यहवीर्यध्वं महास्महि प्रतिगामातनोभिर्मारधामत्विषते सोमराजन् जातवेदो भुवनस्य रेतयः सिञ्च तपसो युज्यनिष्यते अग्निमश्वत्थातिरिहव्यवाहकं शिमे गर्भान् जनयन्यो मयो भूः घृतप्रदीको घृतयो निरग्निकृतैः समिद्धो कृतमस्यान्नम् घृतप्रशस्वादरितो वहन्ति घृतं पिबन् चिकितादिक्षिदेवान् आयुक्ताग्ने हविनो जुषानो घृतप्रदीको घृतयो निदेधे घृतं पीत्वा मधुचारकृत्यं पिदेव पुत्रमभिरक्षतादिमम् अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितप्रसव ब्रह्मजिज्ञानं प्रथमं पुरस्तादुषेमतस्तुरुचो वेन आवह सबुद्धया पपमा अस्य विष्टाचतश्चयो नमसतश्चिवः ओं भू ब्रह्माणमावाहयामि प्रजापतिमावाहयामि पितामहमावाहयामि हिरण्यगर्भमावाहयामि ब्रह्मणे नमः इदमासनं सोमो धेनुकं सोमो अर्वन्तभाषकं सोमो वीरङ्करमन्यन्तरात् साधन्यं विद्युत्यकं च भेगं तिस्रवणं योधरा च तस्मै ओं भूः सोममावाहयामि ओं भवर्यज्ञाङ्कमावाहयामि ओं सवरिन्दमावाहयामि ओं भूर्भवस्वश्चन्द्रमावाहयामि सोमस्य इदमासनं ब्रह्मणे नमः सर्वोपचारान् समर्पयामि सोमाय नमः सर्वोपचारान् समर्पयामि ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्धयित्वन्नागस्य पुष्टे यजमानोऽस्ते सप्तर्षीनागं सुकृतां यत्र नागस्तत्रेमं यज्ञं यजमानं च धेः ओं प्रोक्ष्या सोम प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्धयित्वन्नागस्य पुष्टे यजमानोऽस्ते सप्तर्षीनागं सुकृतां यत्र नागस्तत्रेमं यज्ञं यजमानं च धेः ओं प्रोक्ष्या पवित्रे स्तो वैष्णव्ये स्तो यज्ञये स्तो वायुभूते स्तो विष्णोर्मनसा भूते स्तो यज्ञस्य पावनेस्तः परशुज पवित्रे स्तो वैष्णव्यो देवसवितप्रसवनात् तच्छित्रेण पवित्रे नमसो सूर्यस्य रश्मिभिरवो देवीरग्रे भवो अग्रे कुमोग्रयमं यज्ञं यदाग्रे
यज्ञपदन्धत्त युष्मानिन्द्रो वृणीत पुत्रतूर्ये योजमिन्द्रमरुणीर्थं वृत्रतूर्ये प्रोक्षितास्था विष्णुमावाहयामि महाविष्णुमावाहयामि सदा विष्णुमावाहयामि व्यापिनाराजनमावाहयामि ब्रह्मणप्रणेष्यामि गिडमानवाजं गिच्छा प्रणयज्ञं देवता वर्धयित्वन्नाकस्य पुष्णेयमानोऽस्ते सप्तर्षीनागं सुहृदां यत्र लोकस्तत्रेमं यज्ञं गिडमानं च धीः ॐ प्रणया सोमापप्रणेष्यामि गिडमानवाजं गिच्छा प्रणयज्ञं देवता वर्धयित्वन्नाकस्य सप्तर्षीनागं सुहृदां यत्र लोकस्तत्रेमं यज्ञं गिडमानं च धीः ॐ प्रणया प्रणयित्वा पो देवी प्रणयानि यज्ञं सुखं साधयन्तुनः इदं वदन्ति कृतमिष्टापदाकसहस्रपोषं यजमानेऽञ्चतीः प्रजापतिमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निशोमावाहयामि प्रजापतिमावाहयामि ब्रह्माणमावाहयामि इन्द्रमावाहयामि वसूनावाहयामि मरुदावाहयामि रुद्राणावाहयामि आपावोपस्पृश्य श्रीमहाविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनावाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षदेवतसोमावाहयामि औपासनिक्यमावाहयामि विश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यभागे प्रजापतेर्ष्टनोभामि ब्रह्मणेर्ष्टनोभामि इन्द्रायर्ष्टनोभामि अग्नेयर्ष्टनोभामि सोमागिरिष्टनोभामि अग्नेयर्ष्टनोभामि सोमागिरिष्टनोभामि अग्निशोमाभ्यां कृष्णनोभामि प्रजापतेर्ष्टनोभामि ब्रह्मणेर्ष्टनोभामि इन्द्रागिरिष्टनोभामि वसुभ्योष्टनर्वभामि मरुद्भ्योष्टनर्वभामि रुद्रेभ्योष्टनर्वभामि आपावोपस्पृश्य श्रीमहाविष्णवेष्टनर्वभामि बृहस्पतेर्ष्टनर्वभामि मित्रागिरिष्टनर्वभामि वरुणागिरिष्टनर्वभामि आदित्येभ्योष्टनर्वभामि अश्विभ्यां पूष्णेष्टनर्वभामि कक्षागिरिष्टनर्वभामि कक्षदेवता सोमागिरिष्टनर्वभामि औपासनयज्ञागिरिष्टनर्वभामि यज्ञदेवता विश्वेभ्यो देवेभ्यो ज्येष्ठनर्वभामि सर्वदेवेभ्यो दृष्टनर्वभामि आद्यं तृप्यधिस्रयामि जलं तृप्यधिस्रयामि अग्ने द्योतरसे समिधि स्वाहा अमृतमशिवारुणमसि अन्तरिदकं रक्षोऽन्तरिदा अनातयः प्रतिष्ठकं रक्ष प्रतिष्ठा अनातयः चित्पतिस्थापनात् तच्छिद्रेण पवित्रेण वधो सूर्यस्य रश्मिभिः स्वाहा वाक्पतिस्थापनात् तच्छिद्रेण पवित्रेण वधो सूर्यस्य रश्मिभिः स्वाहा देवस्ताजपदापनात् तच्छिद्रेण पवित्रेण वधो सूर्यस्य रश्मिभिः स्वाहा करसम्पूर्णावासमिधो गृहीत्वा मूलाग्राभ्यां कृतं स्पर्शयित्वाभ्यर्च्य अक्षत आज्य चरुभिः इमामे अग्नैष्टगाधेन वसन्त्वेकाच शतञ्च सहस्रञ्च युतञ्च नियुतञ्च प्रयुतञ्च अर्पदञ्च न्यर्पदञ्च समुद्रस्य मध्यञ्चान्तस्य परार्थस्य इमामे अग्नैष्टगाधेन वसन्ते इन्द्राय नमः अग्नये नमः यमाय नमः निरृतये नमः वरुणाय नमः वायुमे नमः कुबेराय नमः ईशानाय नमः अग्नये नमः जातवेदसे नमः सहोदसे नमः जनाप्रमे नमः विसर्पणे नमः वैश्वानराय नमः जातवेदसे नमः अदितेन मन्यस्व हनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविदपृथुवा षष्टिशतसहस्रान्निगितमक्षयमृतमानय अयन्तयुग्म आत्मा जातवेदस्तेनेत्य स्ववर्तस्वदेतवर्तगिरास्मान् प्रजगापशविर्ब्रह्मवर्चसेनान्नाद्येन समेधय स्वाहा वायुव्यादाग्नेयान्तं प्रजापतये स्वाहा नैऋत्यादीशानान्तं इन्द्राय स्वाहा अग्नये स्वाहा सोमाय स्वाहा अग्निशोमाभ्याग स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इन्द्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा आपावोपस्पृश्य श्रीमहाविष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा अस्यभ्याग स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षदेवता सोमाय स्वाहा उपासनयज्ञाय स्वाहा यज्ञदेवता विश्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा द्रव्याभिकार्य ओं भू स्वाहा ओं भव स्वाहा ओं सव स्वाहा ओं भूर्भुव स्वः स्वाहा अदितेन्वमग्रस्ताः हनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसवेतः प्रासावीः ओं भूः भूर्भुवस्वरमस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः महिमाहिक महोत्सवाक्यंजक्रमणि उपासनाग्नो आघारान्ते स्वरमन्त्र अक्षरक्रिया दोष प्रायश्चित्तार्थं मतो देवादि षट्मैष्णवहमं होष्ये अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविदः प्रसुवा ओं अतो देवा अमन्तनो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः स्वाहा इदं विष्णुर्विचक्रमे त्रेधा न दधे पदं समूढमस्य भागं सुरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णो कर्माणि विस्तृतो व्रतानि पुष्पशे इन्द्रस्य सखा स्वाहा तद्विष्णो परमं पदकं सदा पश्यन्ति सूर्यः दिमे वदक्षुणाद्रग स्वाहा तद्विप्रासोऽपि मन्यमो जाग्रवागं सस्यमिन्धरे विष्णोर्यत्र मम पदक स्वाहा ओं भू स्वाहा ओं भव स्वाहा ओं सव स्वाहा ओं भूर्भुव स्व स्वाहा अदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसविदः प्रासावीः
హరి దగ్గరనే ఉన్నాడందాక పారనీదు, హరి దగ్గరనే ఉన్నాడందాక పారనీదు. కురుచలోనే మగుడు గోవిందు మాయా, హరి దగ్గరనే ఉన్నాడందాక పారనీదు. కురుచలోనే మగుడు గోవిందు మాయా, హరి దగ్గరనే ఉన్నాడందాక పారనీదు. చెనకి పంచేంద్రియపు చెరువులైదింటికి మనసనడిది ఒకటి మహాప్రవాహము. చెనకి పంచేంద్రియపు చెరువులైదింటికి మనసనడిది ఒకటి మహాప్రవాహము. దినము పారుచునుండు దిగువకు వెళ్ళలేదు, తనలోనే తాను ఇగురు దైవమాయా. దినము పారుచునుండు దిగువకు వెళ్ళలేదు, తనలోనే తాను ఇగురు దైవమాయా. హరి దగ్గరనే ఉన్నాడందాక పారనీదు. కురుచలోనే మగుడు గోవిందు మాయా, హరి దగ్గరనే ఉన్నాడందాక పారనీదు. పంచభూతాల తోటలైదింటికి కాలమని ఎడిది ఒక్క కాలువ శ్రుత్వేవ కామస్య తృప్యాని దక్షిణానాం ప్రతిగ్రహే మనసశ్చిత్తమాగూతిం వాజః సత్యమశేమహే పశూనాం రూపమన్నస్య యశశ్రీ శ్రీగతాం మయీ రోచనో రోచమానః శోభనః శోభమానః కళ్యాణః. ఓం శ్రౌతస్మార్తాదికం కర్మణిఖిలం ఏన సూత్రితం తస్మై సమస్త వేదార్థవిదే విఖనసే నమః. అథ భగవతో మహాపురుషస్య శ్రీమదాదినారాయణస్య అచింత్యాపరిమితశక్త్యా భ్రయమానస్య మహాజలౌఘస్య మధ్యే పరిభ్రమమానానాం అనేకకోటి బ్రహ్మాండానాం ఏకతమే పృథివ్యప్తేజో వాయువ్యాకాశ అహంకార మహదవ్యక్తాఖ్య సప్తావరణైరావృతే అస్మిన్ మహది బ్రహ్మాండే ఆధారశక్తి శ్రీవరాహ కూర్మానంతాష్టదిక్కజో పరిప్రతిష్ఠితానాం అతల వితర సుతల తలాతల రసాతల మహాతల పాతానాఖ్య సప్తలోకానాం ఊర్ధ్వభాగే భూలోకే భువర్లోక సువర్లోక మహర్లోక జనోలోక తపోలోక సత్యలోకాఖ్య షల్లోకానాం అథోభాగే మహానాలాయమానస్య ఫణిరాజస్య శేషస్య సహస్రఫణామణిమండలమండితే ఐరావతపుండరీకవామన కుముదాంజన పుష్పదంత సార్వభౌమ సుప్రదీకాఖ్య అష్టదిగ్దండి శుండాదండోత్తంభితే అమరాపదే తేజోపదే సంయమనే రక్షోపదే సింధుపదే గంధవత్యలకాపదే యశోపదేత్యష్టదేవపురీ విరాజితే ఇంద్రాగ్నియమ నిరృతివర్ణవాయు కుబేర ఈశానాఖ్య అష్టలోకమాలక పరిపాలితే లోకాలోకాచలవలయతే లవణేక్షుసురా సర్పితక్షేర సుత్తోదకాఖ్య సప్తార్ణవ పరివృతే జంభో ప్లక్ష కుశక్రౌంచ శాకశాల్మలి పుష్పరాఖ్య సప్తద్వీపద్వీపదే మాహేంద్రమలయ సఖ్య అదృక్షద్వింధ్యపారయాత్రాఖ్య సప్తకుల పర్వత విరాజితే భారత కిం పురుష హారీరామృతపత్రాశ్వకేతుకమాలక హిరణ్యకరమణక కురువర్షాఖ్య నవవర్షాణాం మధ్యే భరతవర్షే ఇంద్రకసేరుతామ్రగభస్తి పున్నాక గంధర్వ సౌమ్యమరుణ భరతాఖ్య నవఖండానాం మధ్యే భరతఖండే మమ అనేక జన్మసూయ జన్మ నిచాయేత దక్షిణ పర్యంతం బాల్య యౌవన కౌమార వార్ధకేశ రహస్య ప్రకాశే చ
आवृत्त अनावृत्त महापातकादि समस्त दुरितक्षयार्थं दश पूर्वेषां दशा परेषां मत्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीपाकलोहित धामा तपसंघातकालसूत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्या तनै सूर्यमण्डलपर्यन्तं कृतरासेन वर्षसहस्रावधाने एकैकजनापकर्षणक्रमेण सर्वरास्यपकर्षणसंहितकाले श्रीहरिलोके निवासथित्यर्थं त्रिगणीकृत अग्निष्टोम अतिरात्राप्तोर्यामशान्तपरवाजपेय पौण्डरीकाश्वमेधाधि शतकृतपुण्यफलावाप्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सामीप्य सारूप्य सायुज्यपदमिति चतुर्विधा मोक्षफलसित्यर्थम् अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य परव्यूह विभव अन्तर्यामि अर्चावतार स्वरूपस्य श्री भूनीलासमेत श्री श्रीनिवास स्वामिनः श्री विखनोमनीन्द्रमदानसारविर्भृक्वादिभिर्मन्वादिभिर्वशिष्टादिभिः दिव्य महर्षिभिः ऋक्तगुह्य धर्म पुराण इतिहास कल्पोक्त सकल फलावाप्यर्थं कन्यादानं करिष्ये। ओम अस्य श्रीमदादिनारायणस्य अनेक कोटि ब्रह्मांड नायकस्य अनंत कल्याण गुणगणगाम्भीर्यस्य दिव्यमंगल विग्रहस्य सिंहचक्रशार्ंग कौमोदकी नंदकस्य श्रीमतो वैकुंठ नायकस्य श्रीमत् वैखानस भगवत शास्त्रोक्त मार्गेण आंगीन समारहस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य परव्यूह विभव अंतर्यामि अर्चावतार रूपस्य श्री महाविष्णोः परब्रह्मणो नत्रे आंगीरस बारहस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारण भूषस्य मूल प्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रय कर्मणोख्याति वशात् व्युत्पत्ति स्थितिलय कारण भूषस्य श्री महाविष्णोः परमासुदेव शर्मणः पौत्राय आंगीरस बारहस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवता निकुट मकुट मणिगण विसृंभित पादारविन्दस्य श्री महाविष्णोः आदिनारायण शर्मणः पुत्राय आंगीरस बारहस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवाय भक्तलोक परिमालनाय किरीटहार केयूर दिव्याभरण भूषिताय दिव्य पीतांबरधराय दिव्यमाल्योभिशोभिताय निजावताराय स्वर्ण गरुड वाहनारूढ़ाय अचिंत्य दिव्याद्भुत नित्य यौवन स्वभाव लावण्य तेजोर्त्राकराय अखिल शाखाध्यायिनो श्रवण नक्षत्रे मकर रासौ जाताय श्री श्रीनिवास परब्रह्मणे वराय ऋग्यजुस्सामाधर्मण सकल वेदाध्यायिनीं भार्गवस्यमन आपनवान और्ववैदल पंचारुषेय प्रवरान्विता भार्गवस गोत्रोद्भवीं सर्वालंकारवतीं सर्वांगना सम्मोहन संसेवित पादारविन्दां श्री महाविष्णोः वक्षस्थल निवासिनीं अयोनिजां भृगोः संकल्पतनयां उत्तर फल्गुनी नक्षत्रे कन्या रासौ जातायां श्री श्रीदेवी नाम्नीमिमां कन्यां दास्यामि ऋग्यजुस्सामाधर्मण सकल वेदाध्यायिनीं काश्यप आवत्सारणी ध्रुवत्रगारुषेय प्रवरान्विता काश्यपस गोत्रोद्भवीं सर्वालंकारवतीं सर्वांगना सम्मोहन संसीमित पादारविन्दां श्री महाविष्णोः अत्यंत मनोहरीं अत्यंत सौंदर्यवतीं बहु श्यामलांगीं कश्यप प्रजापतेः संकल्पतनयां रेवती नक्षत्रे मीनरासौ जातायां श्री भूदेवी नाम्नीमिमां कन्यां दास्यामि कन्यां कनक संपन्नां कनकाभरणैर्युतां दास्यामि विष्णवे तुभ्यं ब्रह्मलोकजगीर्षया कन्यां सालंकृतां साध्वीं सुशीलाय समेतचेत् प्रयतोऽहं प्रयच्छामि धर्मकामार्थसिद्धये विश्वम्भरा सर्वभूता साक्षिण्यः सर्वदेवताः मिमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः कन्यादानमुहूर्तः सुमुहूर्त अस्तु।
ఓం ప్రజాపతి సోమగుం రాజానమసృజత తంత్రయో వేద అన్వసృజ్యంత తాన హస్తే కురుత అథ సీతా సావిత్రీ మాంగళ్యం తంతునానేన లోకరక్షక హేతవే కంఠే బధ్నామి శుభయే సాజీవ శరదశతం. శ్రీదేవ్యై నమః. మాంగళ్యధారణ ముహూర్త సుముహూర్త అస్తు. ఓం ప్రజాపతి సోమగుం రాజానమసృజత తంత్రయో వేద అన్వసృజ్యంత తాన హస్తే కురుత అథ సీతా సావిత్రీ మాంగళ్యం తంతునానేన లోకరక్షక హేతవే కంఠే బధ్నామి శుభయే రక్షధ్వం భువనత్రయం. భూదేవ్యై నమః. మాంగళ్యధారణ ముహూర్త సుముహూర్త అస్తు. సుప్రతిష్ఠితమస్తు. లక్ష్మీ నారాయణ యోగము. కమలవాసి నీవు కమలాక్షుడవు పొలతికి నీకు గూడె పొంతనాలు. నెలత కమలవాసి నీవు కమలాక్షుడవు పొలతికి నీకు గూడె పొంతనాలు. వలుద చక్రవాకాలు వనిత కుచాలు వలుద చక్రవాకాలు వైవాహిక మహోత్సవాక్యంజకర్మణి ఉపాసనాగ్నో ప్రధాన హోమం హోష్యే. అదితేన మన్యస్వ అనుమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవిత ప్రసవా. ఓం అగ్నిరేతు ప్రథమో దేవతా నాగుంసోస్య ప్రజాముంచనమృత్య పాశాత్ తదయకుం రాజావరోణమంజరాం యథేజకస్త్రీ పవిత్రమకన్నరోధాత్ స్వాహా. ఇమామగ్నిస్త్రాయతాంగార్హవతిం దీర్ఘమాయుః అసూన్యోపస్థాజేపదామస్తు మాతా పౌత్రమానందమపి ప్రబుధ్యతాం యక్ స్వాహా. ఇమం మే వర్ణశ్రుదేహమత్యాజమృడయ తామవస్సురాజగే స్వాహా. తత్వాయామి బ్రహ్మణా వందమానస్తదాశాస్తి ఇదమానో హవిర్భిః అహేడమానో వరణేహ బౌద్రిషకం సమాన ఆయు ప్రమోషే స్వాహా. తన్నో అగ్నే వృణస్య విద్వాన్ దేవస్య హేడోమజాసతిష్ఠాః యజిష్టో బన్హితమస్సోషడానో విశ్వాన్ ద్వేషాగం స ప్రమమతి హ్యస్మత్ స్వాహా. సత్వన్నో అగ్నే భవో భవోతి నేతిష్టో అస్యావశతో వ్యష్టౌ అభయక్ష్మణ వృణకం మృడానో వేహమృడేకం సహమో నయేధి స్వాహా. త్వమగ్నే అయాస్యయాసన్మనసాహితః అయాసన హవ్యమోహిడేయానో దేహిభిషడ్గ స్వాహా. ఓం భూ స్వాహా ఓం భవ స్వాహా ఓం స్వ స్వాహా ఓం భూర్భవ స్వ స్వాహా. అదితేన్మమగ్రస్తాః అనుమతేన్మమగ్రస్తాః సరస్వతేన్మమగ్రస్తాః దేవసవిత ప్రాసామేః. అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రీపదే పురుషోత్తమస్య శ్రీ భూనిలాసమేత శ్రీనివాస స్వామినః వైవాహిక మహోత్సవాక్యంజకర్మణి ఔపాసనాగ్నౌ లాజహోమం హోష్యే. అదితేన మన్యస్వ అనుమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవిత ప్రసవా. ఇమాన్ లాజానామిత్యభిఘార్య. ఓం ఇమాన్ లాజానావపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సంవననాం తదగ్నిరనుమన్యతాం.
ययन्नार्युबभ्रूतेऽग्नौलाजानावपन्ते दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा उदायुषास्त्वायुषो दोषधेनागुं रसेनोत्पद्यन्यस्य सुष्मेनोधस्ताममृतागुम् अणे विश्वामुदत्वया वयन्धारावुदन्या इव अतिगाहे महित्विषः ॐ इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनां तदग्निरनुमन्यताम् ययन्नार्युबभ्रूतेऽग्नौ लाजानावपन्ते दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा ॐ भूस्वाहा ॐ भवस्वाहा ॐ स्वस्वाहा ॐ भूर्भुवस्वस्वाहा अदितेन्ममग्रस्ताः नमदेन्ममग्रस्ताः सरस्वतीन्ममग्रस्ताः देवसविदः प्रासावीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाकिञ्चकर्मणि औपासनाग्नौ सर्वप्रायश्चित्तार्थमतो देवादशत्मैष्टमहोमं होष्ये अदितेन मन्यस्व नमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविदप्रथमा ॐ अतो देवा अवन्तनो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः स्वाहा इदं विष्णुर्विचक्रमे त्रिधानदधेवनं समूढमस्य भागं श्रे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्यतगतो प्रदानि पुष्पसे इन्द्रस्य गित्यस्सखा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवे प्रदक्षिणातर्ग स्वाहा तद्विप्राजो विपञ्चमो जाग्रवागं सस्यमिन्धरे विष्णोर्यत्र मम पदक स्वाहा ॐ भूस्वाहा ॐ भवस्वाहा ॐ स्वस्वाहा ॐ भूर्भुवस्वस्वाहा अदितेन्ममग्रस्ताः अनुमदेन्ममग्रस्ताः सरस्वतेन्ममग्रस्ताः देवसविदप्रासावीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाकिञ्चकर्मणि औपासनाग्नौ कर्मधात्पुण्यार्थमुपरिष्टादन्तहोमं होष्ये अदितेन मन्यस्व अनुमदेन मन्यस्व सरस्वतेन मन्यस्व देवसविदप्रसुभा ॐ यदस्य कर्मणोचरेरजं यत्वान्योनिमहाकरम् अग्निष्टस्विष्टकृतान् सर्वकस्विष्टकं जहोदङ्गरोतु स्वाहा अग्नये स्विष्टकृते होताहुतेनां कामानाकं समर्थयित्रे स्वाहा अग्नये स्वाहा अग्नये नाराय स्वाहा अग्नये नपतये स्वाहा प्रजापतये स्वाहा इन्द्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वाभ्यो देवताभ्यः स्वाहा सर्वत्रैवादिष्टकं सर्वत्रे वानादिष्टं देवतमस्मै स्वाहा अग्नये स्विष्टकृते स्वाहा वास्तुपते नमो वास्तुपतये स्वाहा जन्म आत्मनो मिन्दा भूतग्निस्तत्पुनरः जातवेदा विचर्षणि स्वाहा पुनरग्निश्चक्षुर्धात्पुनरिन्द्रो बृहस्पतिः पुनर्मे अश्विनायमं चक्षुरादत्तमक्षो स्वाहा इष्टेभ्यः स्वाहा पश्चादनिष्टेभ्यः स्वाहा भेषदन्तरिच्यै स्वाहा निष्कृत्यै स्वाहा दौराध्यै स्वाहा दैवीभ्यः स्वाहा तनूभ्यः स्वाहा अर्ध्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा येधोऽस्येधे क्षेमहि स्वाहा समिधसितेजो मयिधेहि स्वाहा यमस्य धीमहि मृत्योर्मे बाहि स्वाहा सूर्यस्य धीमहि चक्षुर्मे बाहि स्वाहा सोमस्य धीमहि चित्तं मे बाहि स्वाहा वायोर्धीमहि प्राणान्मे बाहि स्वाहा ब्रह्मणो धीमहि बुद्धिं मे बाहि स्वाहा सप्तदे अग्ने सप्त सप्तदिक्वा सप्तर्षयः सप्तधाम प्रजानि सप्तहोत्रा सप्तधात्मा यजन्ति सप्तयोनिरावृत्वा कृतेन स्वाहा रतधानभित्वान नष्टभृतेन पूर्णमाहुतिञ्जुहोमि मनसा प्रजापतये स्वाहा अग्निर्भक्तं वेदन भक्तं ज्योर्भक्तं पृथिवी भक्तं वोषाधे वनस्पतिगन्धर्वाप्तरश्चैव भक्तम् अग्निर्जैनं वेद जैनं ज्योर्जैनं पृथिवी जैनं वोषाधे वनस्पतिगन्धर्वाप्तरश्चैव जैनं समन्दाम्बृहर हविषा कृतेन समादित्यैरवसभिस्सं मरुद्भिः समिन्द्रेण विश्वेभिर्देवेभिरङ्क्ताम् दिव्यं नभो गच्छतु यत् स्वाहा आद्यशेषम् इंद्राय जहोमि स्वाहा अग्निस्तृप्यदो वेदस्तृप्यदो ज्योस्तृप्यदो पृथिवीस्तृप्यदो ब्रह्माद्यास्तृप्यन्ताम् वोषाधि वनस्पतिगन्धर्वार्थस्य तृप्यन्ताम् मे दक्षिणपितृपिता महाप्रपितामहाश्चाक्षय्यमतृप्यन्ताम् अदितेन्मम कृस्ताः नमदेन्मम कृस्ताः सरस्वतेन्मम कृस्ताः देवसविधप्रासावीः आवाहन देवताभ्यो नमः यदा सुखं यदा स्थानं प्रवेशयामि पवित्रं मे भूयात् स्वाहा पूर्णमसे अक्षेदमक्षत्ये जुहोमि अक्षेदमसि ममे ज्येष्ठाः प्रात्यान्ति देवार्पजो मार्जयन्तां दक्षिणायां दिशमासां पितरो मार्जयन्तां बुदीत्याम् ओम वरिष्ठाकपरेष्टोग्रमजो अपापधेन त्वेषंवजो अपापधे स्वाहा ऊर्ध्वं यज्ञं यदम्मारे एकवर्तमत्र मेधा मट्मन् पृथिव्या दिवो वा विष्णवतवा
पृथिव्या स्वाहा पश्चिमतः परिधिमपनया दक्षिणतः परिधिमपनया उत्तरतः परिधिमपनया पश्चिमतो विष्णोः सदनमसि दक्षिणतो विष्णोः सदनमसि उत्तरतो विष्णोः सदनमसि प्राच्यां विष्णोः सदनमसि सर्वानन्यान् प्रथमोक्या ग्रन्थेन विस्तृत्य अर्भिप्रोक्ष्य आप्यायन्तामापवोषधियो मरुतां पृषदगिस्तजमं गच्छति नो न वृष्टिमेरगि स्वाहा शुद्ध्यन्तां देवसदनगं शुद्ध्यन्तां देवसदनम् नित्यकं सर्वयज्ञकृतं भवेत् अग्निमार्तयो भूतिः आदित्यस्वमो नमः त्रयायुषं जपदग्ने कश्यपस्य त्रयायुषं यद्देवानां त्रयायुषं दीर्घायुत्वाय बलाय सिताय सितं च वर्चसे त्रयायुषम् आबोहिष्टामयो भवस्तानपूर्ते तथातरामहेरणाय दक्षसे योमस्य विदमोरसस्तस्य भार्यते हनः उदतेरवमात्रः तस्मारङ्गमामवो यस्य क्षया जन्वधः आपो जनयथा जनः मन्त्रहीनं क्रियाहीनं भक्तिहीनं हुदासनाय कृतन्तमया देव परिपूर्णन्तरस्तुते प्रायश्चित्तान्यशेषानि होमकर्मात्मकानि मयि तानि शेषापचेजानां कृष्णानुस्मरणं ब्रह्मकायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि ब्रह्मणे नमः सोमाय नमः प्रणपाद्रिघ्याचमनीं समर्पयामि ब्रह्मणे नमः सोमाय स्थानं प्रवेशयामि अग्निपुरुषाय नमः गुडोपहारं निवेदयामि आज्योपहारं निवेदयामि अग्निपुरुषाय नमः सर्वोपचारान् समर्पयामि भगवत्समारोपणं सर्वं श्रीनिवासार्पणमस्तु यज्ञेश्वराय नमः यदा सुखं यदा स्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च सर्वं श्री भूनीलासमेत श्रीनिवासार्पणमस्तु सर्वं श्रीकृष्णार्पणमस्तु
పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు పేరంటాండ్ల నడిమి పెండ్లి కూతురు విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు పతి పెరరేచి నిదివో పెండ్లి కూతురు. विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि. हरे वेङ्कटेश प्रसीद प्रसीद. प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ.